श्री श्रीगणेशाय नमः श्रीशारदासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ कामेश्वरी प्रियायैव करुणा चेतसे। कपालिवरहस्ताय बिल्वपत्रं समर्पये परात्पराय पूज्याय प्रणवाक्षररूपिणे पिङ्गलाक्षाय रम्याय बिल्वपत्रं समर्पये भीमाय भैरवेषाय भी भगनेत्रभिदेशते भगलिङ्गस्वरूपाय बिल्वपत्रं समर्पये विरूपाक्षाय वीराय विश्वरूपधराय च विश्वंभरप्रपूज्याय बिल्वपत्रं समर्पये उमालोलाय शान्ताय विलो बिल्वपत्रं समर्पये बिल्वपत्रपे अजपजपुष्टा आद्यरिताय चजैकपास्व बिल्बपत्रं समर्पये अहिर्बुद्धाय वाण्याय अविद्यादोषहरिणे अहङ्कारविदुराय बिल्वपत्रं समर्पये शास्त्रेश सर्वशस्त्रधराय च स्वगणे सुप्रसन्नाय बिल्वपत्रं समर्पये चण्डिकेशाय शर्वाय शितिकंठधरायच च चंडविक्रमधीराय बिल्बपत्रपय शाभवी प्रीतिपात्रा गजचर्म विभूषिणे शंभवे देवगण्याय बिल्वपत्र समर्पये भक्ता भवाय भवहारिणे भक्ता प्रदात्रेच बिल्वपत्रम समर्पये भक्ताभीष्टप्रदात्रे च देवपत्रं समर्पये श्रीश्रीकण्ठेश्वरार्पणमस्तु हरिः ॐ तत्सत् श्रीकृष्णार्पणमस्तु